नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। यः पूर्वपक्षः श्रुतः खलु, अद्य सिद्धान्तं पठामः। पूर्वपक्षे किमस्ति? तत्र विदुषाम् उत्क्रान्तिर्नास्ति, कर्मिणामेव उत्क्रान्तिः इति। विदुषाम् इत्युक्तौ उपासकानाम् उत्क्रान्तिर्नास्ति इति पूर्वपक्षे प्राप्ते तत्र सिद्धान्तः उच्यते। समाना चैषा उत्क्रान्तिः वाङ्मनसि इत्याद्या उत्क्रान्तिः विद्वदविदुषोः आसृत्युपक्रमात् भवितुम् अर्हति अविशेषात् इति। तत्र किमस्ति? सूत्रं पश्यतु। समाना च आसृत्युपक्रमात् अमृतत्वञ्चानुपोष्य इति वर्तते। तत्र प्रथमं भागं स्वीकरोतु। समाना नाम का समाना? वाङ्मनसि सम्पद्यते इत्याद्या या उत्क्रान्तिः सा विद्वदविदुषोः समाना वर्तते। कियत्पर्यन्तं सर्वं समानं वा इत्युक्तौ आसृत्युपक्रमात्। श्रुतिः नाम मार्गः। तत्र उत्तरायणमार्गः दक्षिणायनमार्गः इति मार्गभेदो वर्तते खलु। तादृश मार्गप्राप्तिपर्यन्तं या उत्क्रान्तिर्वर्तते सा समाना। मार्गस्तु भिन्नः वर्तते, किन्तु तावत्पर्यन्तं मार्गप्राप्तिपर्यन्तं या उत्क्रान्तिः सा समाना इति। तदेव पश्यतु। एवं प्राप्ते ब्रूमः समाना चैषा उत्क्रान्तिः वाङ्मनसि इत्याद्या विद्वदविदुषोः आसृत्युपक्रमात् भवितुमर्हति अविशेषात् विशेषाभावात्। अविद्वान् देहबीजभूतानि भूतसूक्ष्माण्याश्रित्य कर्मप्रयुक्तः देहग्रहणम् अनुभवितुं संसरति। विद्वांस्तु ज्ञानप्रकाशितं मोक्षनाडीद्वारम् आश्रयते। अवगतं? नाम कर्म प्रयुक्त सन् कर्मी उत्क्रांतो भविष्यति। अयं तु ज्ञानी ज्ञान प्रकाशितं मोक्षनाडी द्वारं मार्गम् अवलम्ब्य बहिरागच्छति इत्येव। किन्तु एतत् सर्वं स्वीकृत्य पञ्चसूक्ष्मभूतानि एवं सूक्ष्मशरीरम् इत्यादिकं सर्वं स्वीकृत्य यद् देहात् बहिरागमनं वर्तते तदागमनं समानमेव। तदेतत् आसृत्युपक्रमादित्युक्तम्। ननु अमृतत्वं विदुषा प्राप्तव्यं, न च तद्देशान्तरायत्वं न च तद्देशान्तरायत्वं तत्र कुतः भूताश्रयत्वं श्रुत्युपक्रमो वा इति। अत्र शङ्का आगच्छति। ज्ञानी यः वर्तते तस्य ज्ञानिनः मोक्षः वक्तव्यः मरणानन्तरं। मोक्षस्तु लोकांतर प्राप्ति रूपो नास्ति खलु। मुक्तिः लोकांतर गमन रूपं वा नास्ति। अत्रैव ब्रह्मैव सन् ब्रह्माप्येति। साक्षात् ब्रह्मणि एकीभूतो भवति सः। एवञ्च लोकांतर प्राप्तिः इत्यादिकं मुक्तौ नापेक्षते। एवञ्च श्रुत्युपक्रम एव नास्ति। एवञ्च श्रुत्युपक्रम पर्यन्तम् उत्क्रान्तिः समाना इति कथं वक्तुं शक्यते? न शक्यते खलु। तदेव ननु अमृतत्वं विदुषा प्राप्तव्यं, न च तद् देशान्तरायत्वं। देशान्तरगमने संभवति इति तु नास्ति।
तत्र कुतः भूताश्रयत्वं श्रुत्युपक्रमो वा इति चेत् उच्यते अनुपोष्य अनुपोष्य च इदम् अदग्ध्वा अत्यन्तम् अविद्यादीन् क्लेशान् अपरविद्या सामर्थ्यात् आपेक्षिकममृतत्वं प्रेप्सते सम्भवति तत्र श्रुत्युपक्रमः भूताश्रयत्वं च अवगतं नाम अत्र मुख्यः मोक्षः न अभिप्रेतः निर्गुणब्रह्मसाक्षात्कारः न जातः सगुणब्रह्मोपासनावशात् तद्बलात् क्रममुक्तिं प्राप्नोति क्रममुक्तिर्नाम इतः सत्यलोकं गत्वा तत्र ज्ञानं सम्पाद्य ततः मुक्तिः इति वक्तव्यम् एतदर्थं तु श्रुत्युपक्रमः अपेक्षते मार्गस्वीकारः अपेक्षते एवञ्च भूताश्रयत्वमपि अपेक्षते एव न हि निराश्रयाणां प्राणानां गतिरुपपद्यते एवञ्च प्राणानां व्यवहारः कदा सम्भवति इत्युक्तौ आश्रितत्वे तेषां प्राणानाम् आश्रयः कः स्यात् इत्युक्तौ जीवद्दशायां पाञ्चभौतिकं शरीरमेव प्राणाद्याश्रयः इति एकम् इदानीमेव आगच्छामि निमेषद्वयं भवतु एवञ्च अत्र आपेक्षिकम् अमृतत्वं चेत् नाम अत्र प्राणधारणं तु वर्तते मुक्तिपर्यन्तं प्राणधारणं वर्तते प्राणानां गतिश्च वक्तव्या प्राणानां गतिः कदा सम्भवति आश्रितत्वे आश्रयस्तु भूतपञ्चकम् इति जीवद्देहे दृष्टम् इदानीं पाञ्चभौतिकं देहमिदम् आश्रित्य प्राणानां सञ्चारः दृष्टः एवञ्च मरणानन्तरमपि प्राणानां गतिः पञ्चभूताश्रितत्वे एव उपपद्यते अतः सूक्ष्मानि पञ्चभूतानि तदा भवन्ति इत्यवश्यं वक्तव्यं नाम विदुषाम् उपासकानामपि इदं समानम् पृच्छतु आचार्य आपेक्षिकम् अमृतत्वम् इत्युक्ते किम् आपेक्षिकम् अमृतत्वम् इत्युक्ते अमृतत्वं नाम किं मरणाभावः इतोपि सम्यक् वक्तव्यं चेत् ब्रह्मप्राप्तिः नाम ब्रह्मैव भवति खलु यः अस्माभिः मोक्षः इति कथ्यते निरतिशयानन्दप्राप्तिः ब्रह्मस्वरूपे ऐक्यम् इति यदुच्यते तत् वास्तवम् अमृतत्वम् आपेक्षिकम् इत्युक्तौ किञ्चित् अपेक्ष्य अमृतत्वम् इदानीं स्वर्गलोकप्राप्तिः यः वर्तते स्वर्गलोकप्राप्तिः या वर्तते तत्र पुनरावृत्तिर्वर्तते किन्तु सत्यलोकप्राप्तिर्या वर्तते तत्र पुनरावृत्तिः अस्मिन् कल्पे न भवति तत्र अग्रे स्पष्टीभविष्यति नाम इदानीं स्वर्गार्थं कर्म कृत्वा स्वर्गं यदा गच्छति कर्म परिसमाप्तौ पुनः प्रत्यागच्छति किन्तु उपासनां कृत्वा सगुणब्रह्मोपासनां कृत्वा यदा लोकान्तरं परब्रह्मलोकं गच्छति न परब्रह्मलोकं न कार्यब्रह्मलोकं चतुर्मुखब्रह्मलोकं यदा गच्छति तदा तस्य अस्मिन् कल्पे पुनरावृत्तिर्न भवति यदि तस्य ज्ञानम् उत्पद्यते तर्हि कल्पान्ते सः मुक्तो भविष्यति यदि ज्ञानं नोत्पत्स्यते तर्हि प्रत्यागच्छति इति वक्तव्यम् एवञ्च स्वर्गापेक्षया अत्र पुनरावृत्तिराहित्यम् अधिकं दृश्यते नाम तदपेक्षया अधिककालवासः अत्र वर्तते एवञ्च स्वर्गमपेक्ष्य इदम् अमृतत्वमिव वस्तुतः अमृतत्वं नास्ति अपि तु स्वर्गमपेक्ष्य अमृतत्वमिव वर्तते इति कृत्वा आपेक्षिकम् अमृतत्वम् इति अवगतं वा आमाचार्य किमपि नास्ति किञ्चित् स्वतः अमृतत्वस्वरूपं न अपि तु स्वर्गम् अपेक्ष्य इदम् अधिककालावस्थायित्वात् अमृतत्वमेव भाति इत्येव अभिप्रायः एवञ्च अत्र आपेक्षिकमेव अमृतत्वम् अभिप्रेतम् अनुपोष्य इदम् अदग्ध्वा अत्यन्तम् अविद्यादीन् क्लेशान् अपरविद्यासामर्थ्यात् आपेक्षिकम् अमृतं प्रेप्सते एतावता सगुणब्रह्मोपासनेन अविद्याबीजदाहो न भवति अविद्याबीजं तथैव अवतिष्ठते किन्तु
तत्र गत्वा तत्र लोकान्तरे चतुर्मुखब्रह्मलोके गत्वा तत्र वेदान्तश्रवणादिकं कर्तुं सः प्रभवति। यदि ब्रह्मज्ञानम् उत्पत्स्यते तस्य तदा मुक्तो भवति। यदा ब्रह्मज्ञानं नोत्पत्स्यते तदा कदाचित् नाम तथा एवमपि भविष्यति इति वर्तते। एवञ्च यदा ब्रह्मज्ञानं नोत्पत्स्यते तर्हि प्रत्यावृत्तिरेव स्यात्, पुनरावृत्तिः। सम्भवति तत्र श्रुत्युपक्रमः भूताश्रयत्वञ्च न हि निराश्रयाणां प्राणानां गतिरुपपद्यते तस्माददोषः। एवञ्च आश्रित्युपक्रमात् विदुषाम् अविदुषाञ्च उत्क्रान्तिः समाना इति अत्र स्थापितम्। अयं विषयः अवगतः खलु? अग्रे गच्छामि। आम् आचार्य। संसारव्यपदेशाधिकरणम्। तदापीते संसारव्यपदेशात्। तेजः परस्यां देवतायाम् इत्यत्र प्रकरणसामर्थ्यात् तत् यथा प्रकृतं तेजः साध्यक्षं सप्राणं सकरणग्रामं भूतान्तरसहितं प्रयतः पुंसः परस्यां देवतायां सम्पद्यते इत्युक्तं। कीदृशी पुनरियं सम्पत्तिः स्यात् इति चिन्त्यते। भवतु एतावत्पर्यन्तं वाक् मनसि सम्पद्यते, मनः प्राणे, प्राणस्तेजसि इति पर्यन्तं सञ्जातम्। इदानीं तेजः परस्यां देवतायां सम्पद्यते। परादेवता इत्युक्तौ शुद्धचैतन्यमेव। तस्यां परायां देवतायां तत्र छान्दोग्ये वर्तते। देवता इति शब्देन नाम सत् इति आरभ्य प्रकृत्य तदनन्तरं परादेवता इति शब्दप्रयोगः तत्र कृतः छान्दोग्ये षष्ठाध्याये। अतः तत्रैव षष्ठाध्याये एव खलु अयं खण्डः वर्तते, अयं मन्त्रः। अतः तत्र तदेव वदति तेजः परस्यां देवतायाम् इति। एवञ्च या परादेवता वर्तते शुद्धचैतन्यरूपा तस्यां कीदृशी सम्पत्तिः इति इदानीं चर्चा। तदेव पश्यतु। तेजः परस्यां देवतायाम् इत्यत्र प्रकरणसामर्थ्यात् तत् यथा प्रकृतं तेजः साध्यक्षं सप्राणं सकरणग्रामं भूतान्तरसहितं नाम तेजः पदार्थः एतादृशः वर्तते। एवञ्च जीवः इति सोपाधिकः जीवः प्रयतः पुंसः परस्यां देवतायां सम्पद्यते इत्येतद् उक्तम्। कीदृशी पुनरियं सम्पत्तिः स्यात् इति चिन्त्यते। तत्र आत्यन्तिकः एव तावत् स्वरूपप्रलयः इति प्राप्तं। तत्प्रकृतित्वोपपत्तेः भवतु। इदानीं तेजः परस्यां देवतायाम् इत्यत्र तेजःशब्देन किं ग्राह्यम् इत्युक्तौ जीवः न ग्राह्यः, किन्तु अत्र उक्तरीत्या साध्यक्षं सप्राणं सकरणग्रामं भूतान्तरसहितं यत् तेजः जीवस्य उपाधिभूतं नाम प्रयतः पुंसः नाम म्रियमाणस्य पुरुषस्य म्रियमाणस्य मनुष्यस्य यद्वर्तते उपाधिभूतं तेजः तत् तेजः परस्यां देवतायां लयमेव प्राप्नोति इति पूर्वपक्षः। कुतः? तत् प्रकृतिः। संशयः सम्यक् न भवति। किं भो? संशयः अत्र संशयः कः इति वा? आम्। अधिकरणे संशयः कः इति नाम तेजः परस्यां देवतायाम् इत्यत्र इयं परस्यां देवतायां सम्पत्तिरुच्यते खलु, तत्र प्रलयः इत्युच्यते वा अथवा पूर्वोक्तरीत्या तत्प्रधानं सदवतिष्ठते। नाम अत्र किमपि नास्ति, बीजरूपेण अवस्थानमिति सिद्धान्ते वक्तव्यम्। नाम इदानीं सुषुप्तौ पश्यतु, सुषुप्तौ अस्माभिः किमुच्यते, अन्तःकरणादिकं सर्वमपि अज्ञाने लीनं भवति इत्युच्यते। किन्तु अन्तःकरणं यद् अज्ञाने लीनं भवति पुनः जागरणे तत् तथैव बहिरागच्छति। बीजरूपेण अवस्थानमिति, तथा अवस्थानमिति सिद्धान्तिनां कोटिः। तथा नास्ति आत्यन्तिकः प्रलयः, नाम पुनः बहिर्यथा नागच्छति तथा लयः इति पूर्वपक्षः।
तत्र अतीव अल्पः भेदः वर्तते, जागरूकतया द्रष्टव्यं। नाम यथा घटस्य विनाशे पुनः तस्यैव घटस्य उद्भवः न भवति खलु, नूतनस्य घटान्तरस्य उत्पत्तिर्वक्तव्यं। तद्वत् लयो वा अथवा यथा पुनः तदेव बहिरागच्छति तथा लयो वा इति संशयः। अवगतं वा? संशयः अवगतः? आमामाम् तत् पश्यतु। तत्र आत्यन्तिकः एव तावत् स्वरूपप्रलयः इति प्राप्तं। तत् प्रकृतित्वोपपत्तेः। नाम ब्रह्मैव सर्वप्रकृतिः खलु सर्वोपादानम्, अतः सर्वोपादानत्वात् तत्र स्वरूपप्रलयः उपपद्यते इति। सर्वस्य हि जनिमतः नाम कार्यत्वविशिष्टस्य इति। नाम यद्यज्जायते तत्सर्वमपि तत्सर्वस्यापि वस्तुजातस्य प्रकृतिः परा देवता इति प्रतिष्ठापितं पूर्वमेव समन्वयाध्याये। तस्मात् आत्यन्तिकी इयम् अविभागापत्तिः इत्येवं प्राप्ते ब्रूमः। आत्यन्तिक एव प्रलयः इति चेत् तदापीते संसारव्यपदेशात् तत् तेज आदि भूतसूक्ष्मं श्रोत्रादिकरणाश्रयभूतम् आपीतेः। अपीतिः नाम मोक्षः। आपीतेः अपीतेः नाम मोक्षपर्यन्तम् आसंसार विमोक्षात् सम्यग्ज्ञाननिमित्तात् अवतिष्ठते। नाम सम्यग्ज्ञाननिमित्तात् संसारमोक्षणात् अवतिष्ठते नाम तावत्पर्यन्तम् अवतिष्ठते इति। अन्वयः एवं कार्यः। अत्र पश्यतु, सम्यग्ज्ञाननिमित्तात् अवतिष्ठते इति न वक्तव्यम्। सम्यग्ज्ञाननिमित्तात् आसंसारमोक्षात् अवतिष्ठते नाम ज्ञानेन मोक्षः यावत्पर्यन्तं नागच्छति तावत्पर्यन्तं तत् तेजः, जीवस्य उपाधिभूतं तेजः तथैव तिष्ठति। स्वरूपप्रलयः न वक्तव्यः इति। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येनु संयन्ति यथा कर्म यथा श्रुतम् इत्यादि संसार व्यपदेशात्। मरणानन्तरं तत्र अग्रिमं जन्म वर्तते इति बहुत्र श्रुतमेव। तत्र वैदिके सिद्धान्ते मरणानन्तरम् अवश्यं जन्मान्तरं भविष्यत्येव खलु। जन्मराहित्यम् एकमेव जन्म इति नैव वदन्ति। एवञ्च मरणानन्तरं संसारस्य व्यपदिष्टत्वात् अन्ये योनिं प्रपद्यन्ते। योनिमित्युक्तौ यथा पुनः जरायुजभावं प्राप्नुवन्ति, मनुष्यदेहः एव लभ्यते। स्थाणुमन्येनु संयन्ति, अन्ये केचन स्थाणुम् अनुसंयन्ति नाम वृक्षरूपेण ते उत्पद्यन्ते। यथा कर्म यथा श्रुतं, तेषां यथा कर्म वर्तते, कर्मणः यद् यथा फलं श्रुतं तत् तथैव भविष्यति इत्यादि संसार व्यपदेशात्। अन्यथा हि सर्वः प्राणसमये एव उपाधि प्रत्ययः सर्वः एव प्रयाणसमयः। तत्र किमस्ति एकवारं पश्यतु। अन्यथा हि प्रायणसमये सर्वः इति वर्तते वा? आम् सर्वे इति सर्वे सर्वः सर्वोऽपि जीवसमूहः प्रायणसमये मरणसमये एव उपाधि प्रत्यस्तमयात् अत्यन्तं ब्रह्म सम्पद्यते। नाम ब्रह्मसम्पत्तिः अत्यन्तमेव स्यात्। अत्यन्तं नाम मोक्षकाले यथा ब्रह्मसम्पत्तिः ऐक्यं भविष्यति तथा सर्वेषां स्यात्। कुतः? अस्माभिः दृष्टं खलु, यथा घटस्य नाशे घटाकाशस्य कुत्र स्थितिः? महाकाशे ऐक्यम् आगच्छति। एवमेव जीवस्य उपाधिभूतं यत् तेजादिकं वर्तते, तस्य तेजादिकस्य प्रयाणसमये मरणकाले एव विनाशे सति तर्हि सः निरुपाधिकः सञ्जातः जीवः। निरुपाधिकः सः ब्रह्मणः भिन्नतया न तिष्ठति, एवञ्च ब्रह्मैक्यं प्राप्नोति। अत्यन्तमेव ऐक्यसम्पत्त्या मोक्षः एव स्यात्। एवञ्च सर्वेषां मरणकाले एव मोक्षः स्यात्। तर्हि सम्यग्ज्ञानानर्थक्यं किन्तु तथा नास्ति।
पुनः संसारव्यपदेशोऽपि वर्तते। अतः इदं वक्तव्यम् आपीतेः आसंसारविमोक्षणात् अवश्यं तेज आदिकं तथैव तिष्ठति इत्येव वक्तव्यं। स्वरूपप्रलयः तत्र न वक्तव्यः। तदेव ब्रह्मसम्पद्यते तत्र विधिशास्त्रम् अनर्थकं स्यात्, विद्याशास्त्रञ्च। विधिशास्त्रं विद्याशास्त्रम् उभयमपि, कर्मकाण्डः अपि अनर्थकः स्यात्, एवं ज्ञानकाण्डोऽपि अनर्थकः स्यात्, उपनिषत्काण्डः। मिथ्याज्ञाननिमित्तश्च बन्धः न सम्यक् दर्शनादृते विस्रंसितुमर्हति। किञ्च अयं बन्धः मिथ्याबन्धः इति उच्यते खलु अस्माभिः। मिथ्यारूपः अयं बन्धः सम्यक् ज्ञानं विना कथं निवृत्तं भवति? सम्यक् ज्ञानेनैव खलु निवृत्तिः वक्तव्या। एवञ्च मरणमात्रेण बन्धनिवृत्तिः वक्तुं न शक्यते। विस्रंसितुम् अर्हति। तस्मात् तत् प्रकृतित्वेपि सुषुप्तिप्रलयवत् बीजभावशेषे तत् प्रकृतित्वेपि सुषुप्तप्रलयवत् बीजभावावशेषैव एषा सत्सम्पत्तिः इति अस्माभिः पूर्वं चिन्तितं खलु। इदानीं प्रश्नः पृष्टः, तदा सुषुप्तौ यथा बीजभावेन लयः, नाम पुनः तथैव बहिरागच्छति यथा, तथैव प्रलयः वक्तव्यः। बीजभावावशेषेण संस्काररूपेण लयः, नाम संस्काररूपेण अवस्थानमिति। एवञ्च तद्वत् प्रकृतेपि संस्काररूपेण लयः तत्र वक्तव्यः। बीजभावावशेषेण एषा सत्सम्पत्तिः इति। अवगतः खलु? अग्रे गच्छामि। भवतु। सूक्ष्मं प्रमाणतश्च तथोपलब्धेः तच्च इतरभूतसहितं तेजः जीवस्य अस्मात् शरीरात् प्रवसतः आश्रयभूतं स्वरूपतः परिमाणतश्च सूक्ष्मं भवितुमर्हति। अवगतं? यथा इन्द्रियादिकं ज्ञानेन्द्रियं वा कर्मेन्द्रियं वा सर्वमपि परिमाणतः स्वरूपतश्च सूक्ष्ममस्ति, अतः इतरैः न दृश्यते। तद्वत् एतद् भूतपञ्चकमपि सूक्ष्मं भवितुमर्हति। कीदृशं सूक्ष्मम् इत्युक्तौ परिमाणतः स्वरूपतश्च। भवतु सूक्ष्मं भवितुमर्हति। तथा हि नाडीनिष्क्रमणश्रवणादिभ्यः अस्य सौक्ष्म्यम् उपलभ्यते। तत्र तनुत्वात् सञ्चारोपपत्तिः, स्वच्छत्वाच्च अप्रतिघातोपपत्तिः, अत एव च देहान् निर्गच्छन् पार्श्वस्थैः नोपलभ्यते। अत्र सुषुम्नानाडी इति योगिनः वदन्ति। अस्माभिः ब्रह्मनाडी इति इतोपि नामान्तरमपि वर्तते। तत्र मूर्धानमभिनश्रुतैक तयोर्ध्वमायन् मृतत्वमेति। शतञ्चैका च हृदयस्य नाड्यः, शतं मुख्यनाड्यः शतं भवन्ति, शतं च एका च हृदयस्य नाड्यः मुख्यनाड्यः, तेषां मूर्धानमभिनिसृतैका नाडी वर्तते, तयोर्ध्वमायन् अमृतत्वमेति अयं जीवः इति तत्र छान्दोग्ये वर्तते। एवञ्च सा अपरा अन्या नाडी इत्युच्यते। योगशास्त्रे सुषुम्ना नाडी इति या प्रसिद्धा ब्रह्मनाडी इति, तादृशनाडीद्वारा अयं जीवः इतरभूतसहितः बहिरागच्छति। एवञ्च नाडीद्वारा बहिरागमनं यदि वक्तव्यं तर्हि अतीव सूक्ष्मत्वं वक्तव्यम्। अतीव तनुत्वे एव नाडीद्वारा बहिरागमनं सम्भवति। अतः अनेन तनुत्वसिद्धिः। स्वच्छत्वात् अप्रतिघातोपपत्तिः, बहु स्वच्छं भवति तदा जीवस्य उपाधिः, अतः एव तस्य अप्रतिघातेन बहिरागमनमपि वक्तुं शक्यते। अत एव च स्वच्छं भवति नाम स्वच्छत्वे कथम् अप्रतिघातः इति वा अभिप्रायः? नाम स्वच्छत्वं नाम अत्र आलोकवत् स्वच्छत्वम् अभिप्रेतम्। नाम आलोकसादृश्यमेव अत्र स्वच्छत्वशब्देन अभिप्रेतम्। इदानीम् आलोकस्य
तथा प्रतिघातः न दृश्यते खलु इदानीं तत्र इदं स्थापितं नाम किमपि कर्टेन् स्थापयितुं अधिकालोके सति कर्टेन् तः अन्तः आगच्छति अन्तः अपि प्रकाशः कथञ्चित् प्रविशति एवञ्च तद्वत् आलोकवत् तस्य नाम स्वच्छत्वेन आलोक्यसाम्यम् उक्त्वा तस्य अप्रतिघातः अत्र उच्यते वस्तुतः ज्ञानरूपत्वात् अप्रतिघातः वक्तव्यः अवगतम् एवञ्च अप्रतिघातत्वे साक्षात् हेतुर्न भवति अपि तु आलोकसाम्ये स्वच्छत्वम् अत्र हेतुः भवितुम् अर्हति तस्य प्रतिघातो न भवति झटिति बहिरागच्छति तत्र द्वारमपि तथा उद्घाटितं भवति बहिर्गन्तुम् प्रश्नस्य समाधानम् आगतं वा नाम अत्र साम्यमात्रेण अत्र स्वच्छत्वम् उक्तम् अप्रतिघाते स्वच्छत्वं हेतुः इति न चिन्तनीयम् अत एव च देहान् निर्गच्छन् पार्श्वस्थैः नोपलभ्यते देहाद् यदा निर्गच्छति तदा पार्श्वस्थैः अयं नोपलभ्यते कुतः अतीव सूक्ष्मत्वादेव इति नोपमर्दे नातः अत एव च सूक्ष्मत्वात् नास्य स्थूलस्य शरीरस्य उपमर्देन दाहादिनिमित्तेन इतरत् सूक्ष्मं शरीरम् उपमृद्यते भवतु अत्र कदाचित् खड्गच्छेदनेन मरणम् आगमिष्यति कदाचित् दाहवशात् मरणम् आगच्छति कदाचित् एक्सिडेंट भवति चेत् सर्वं पिष्टपिष्टं भवति खलु पिष्टमयं तथा मरणं स्यात् कदाचित् सर्वत्रापि देहस्य यदा क्लेदः नाम देहस्य यदा नाशः भवति तदा देहेन सह देहे विद्यमानस्य सूक्ष्मशरीरस्य अपि नाशो भवति वा इत्युक्तौ नैव नाशो भवति अतीव सूक्ष्मत्वादेव देहनाशेपि अस्य नाशो न भवति तदेव दाहादिनिमित्तेन इतरत् सूक्ष्मं शरीरं न उपमृद्यते तस्य उपमर्दः नाम विकारः न भवति अग्रिमं सूत्रम् अस्यैव च उपपत्तेः एष ऊष्मा अस्यैव च उपपत्तेरेष ऊष्मा अस्यैव च सूक्ष्मस्य शरीरस्य एषः ऊष्मा यमेतस्मिन् शरीरे संस्पर्शेण ऊष्माणं विजानन्ति भवतु इदानीम् अत्र अयं सन्देहः भवतु एतादृश लिङ्गशरीरस्य नाम सूक्ष्मशरीरस्य सद्भावे किं प्रमाणं स्थूलशरीरं वर्तते इत्यत्र प्रत्यक्षं प्रमाणम् एतस्य अन्तः सूक्ष्मं शरीरं किञ्चिदस्ति इत्यत्र किं प्रमाणम् इत्युक्तौ तत्रापि प्रत्यक्षमेव प्रमाणं यदा एवं हस्तं स्थापयित्वा पश्यामः जीवदेहं यदि स्पृष्ट्वा पश्यामः तर्हि तत्र औष्ण्यम् उपलभ्यते यदा मृतो भवति तदा औष्ण्यं न भवति कुतो न भवति इत्युक्तौ तेजः प्रधानस्य सूक्ष्मदेहस्य अवस्थानात् ऊष्मा उपलभ्यते तस्य बहिर्गमनात् ऊष्मा नोपलभ्यते इत्येव वक्तव्यम् एवञ्च एतस्य शरीरस्य अन्तः अन्यत् सूक्ष्मदेहं वर्तते इत्यत्र उपलभ्यमाना ऊष्मैव प्रमाणं ज्ञापिका इति अवगतम् अस्यैव च सूक्ष्मस्य शरीरस्य एष ऊष्मा यमेतस्मिन् शरीरे संस्पर्शेण ऊष्माणं विजानाति तथा हि मृतावस्थायाम् अवस्थितेऽपि देहे विद्यमानेष्वपि रूपादिषु देहगुणेषु न ऊष्मा उपलभ्यते खलु अवस्थितेऽपि देहे विद्यमानेष्वपि रूपादिषु देहगुणेषु ऊष्मा न उपलभ्यते जीवदवस्थायामेव तु उपलभ्यते इत्यतः उपपद्यते ऊष्मा तस्यैव सूक्ष्मदेहस्य गुणः इति प्रसिद्धशरीरव्यतिरिक्त व्यपाश्रयः एव एष ऊष्मा तथा च श्रुतिः उष्ण एव जीविष्यन् शीतो मरिष्यन् इति अयं देहः जीविष्यन् उष्णः भवति
मरिष्यन् शीतो भवति नाम तेजोद्रव्य विशिष्टस्य सूक्ष्मदेहस्य अपगमे सति शीतत्वम् आयाति भवतु प्रतिषेधाधिकरणम् इदं तु मुख्यमस्ति नाम ज्ञानिनां उत्क्रान्तिर्नास्ति ब्रह्मज्ञानिनाम् उत्क्रान्तिर्नास्ति इत्यत्र इदम् अधिकरणं नाम सः विचारः अत्र चलति प्रतिषेधादिति चेन्न शारीरात् अमृतत्वं च अनुपोष्य इत्यतः विशेषणात् आत्यन्तिके अमृतत्वे गत्युत्क्रान्त्योरभावः अभ्युपगतः अमृतत्वं च अनुपोष्य इति प्राक्तन अधिकरणे नाम इतः पूर्वं यद्वर्तते तत्र समानाचासृत्युपक्रमादित्युक्त्वा उपासकानाम् आपेक्षिकमेव अमृतत्वम् अतः तेषां गतिर्वर्तते इत्यनेन अर्थादिदमपि सिद्ध्यति आत्यन्तिकः मोक्षः येषां भवति ज्ञानिनां तेषां तु गतिर्वा न भवति उत्क्रान्तिर्वा न भवति तदेव अमृतत्वं चानुपोष्य इत्यतः विशेषणात् आत्यन्तिके अमृतत्वे गत्युत्क्रान्त्योरभावः अभ्युपगतः तत्रापि केनचित् कारणेन उत्क्रान्तिम् आशङ्क्य प्रतिषेधति नाम तत्रापि किञ्चित् अभ्यधिका शङ्कायां तत्र समाधानमुच्यते वस्तुतः पूर्वम् उक्तप्रायं किन्तु तस्य पुनः स्थूणानिखनन्यायेन पुनः अत्र तस्यैव प्रपञ्चः क्रियते अथ अकामयमानः यो कामो निष्कामः आप्तकामः आत्मकामः भवति न तस्य प्राणा उत्क्रामन्ति ब्रह्मैव सन् ब्रह्माप्येति इति बृहदारण्यके श्रूयते अथ अकामयमानः इति प्रकरणं भिद्यते पश्यतु अकामयमानः एतावत्पर्यन्तं कामयमानः सञ्जातः कामी विषये सञ्जातम् इदानीम् अकामयमानः मुमुक्षुः तद्विषये अयम् अकामः निष्कामः आप्तकामः आत्मकामः भवति न तस्य प्राणा उत्क्रामन्ति तस्य प्राणानाम् उत्क्रान्तिर्नास्ति ब्रह्मैव सन् ब्रह्माप्येति इति तत्र उच्यते अतः परविद्या विषयात् प्रतिषेधात् न ब्रह्मविदः देहात् प्राणानाम् उत्क्रान्तिरस्ति इति चेत् नेत्युच्यते यतः शारीरादात्मनः एष उत्क्रान्तिप्रतिषेधः प्राणानां न शरीरात् भवतु अत्र पूर्वपक्षिणाम् अभिप्रायः कः इत्युक्तौ इदानीं न तस्य प्राणा उत्क्रामन्ति इति वर्तते खलु न तस्य प्राणा उत्क्रामन्ति इति श्रुतिबलात् प्राणानां जीवस्य उपाधिभूतानाम् उत्क्रान्तिर्नास्ति प्राणानामेव उत्क्रान्तिर्नास्ति जीवस्य उत्क्रान्तिस्तु भवितुम् अर्हति इति पूर्वपक्षिणाम् आशयः तथा नास्ति जीवस्यैव उत्क्रान्तिः अत्र प्रतिषिध्यते न केवलं प्राणानाम् इति संशयः अवगतः खलु नाम न तस्य प्राणा उत्क्रामन्ति इति जीवोपाधिभूतानां प्राणानामेव केवलम् उत्क्रान्तिनिषेधो वा प्राणोपाधिकस्य जीवस्य उत्क्रान्तिप्रतिषेधो वा इति संशयः तत्र संशये पूर्वपक्षस्तावत् न तस्य प्राणा उत्क्रामन्ति इति श्रवणात् प्राणानामेव उत्क्रान्तिप्रतिषेधः अग्रे इतोपि स्पष्टीभविष्यति पूर्वपक्षिणाम् अभिप्रायः कः इति अतः परविद्या विषयात् प्रतिषेधात् न ब्रह्मविदः देहात् प्राणानाम् उत्क्रान्तिरस्ति इति चेत् नेत्युच्यते यतः शारीरात् आत्मनः एषः उत्क्रान्तिप्रतिषेधः प्राणानां न शरीरात् शरीरात् प्राणाः उत्क्रामन्ति इति न आत्मनः प्राणानाम् उत्क्रान्तिर्नास्ति शारीरात् प्राणानाम् उत्क्रान्तिर्नास्ति इत्येव निषेधः शरीरात् प्राणानाम् उत्क्रान्तिर्नास्ति इति न निषेधः इति तदेव पश्यतु न शरीरात् कथम् अवगम्यते
न तस्मात् प्राणा उत्क्रामन्ति इति शाखान्तरे पञ्चमी प्रयोगात्। शाखान्तरे न तस्मात् प्राणा उत्क्रामन्ति, तस्मात् इत्युक्तौ जीवात् इति। तत्र पश्यतु, पञ्चमी प्रयोगात् सम्बन्ध सामान्य विषया हि षष्ठी शाखान्तरगतया पञ्चम्या सम्बन्ध विशेषे व्यवस्थाप्यते। तस्मादिति इति च प्राधान्यात् अभ्युदय निःश्रेयसाधिकृतः देही सम्बध्यते न तु देहः। भवतु एकत्र नतस्य प्राणा उत्क्रामन्ति इति वर्तते। नतस्य प्राणा उत्क्रामन्ति इत्यत्र तच्छब्देन जीवः गृह्यते चेत् जीवसम्बन्धि प्राणानां देहात् उत्क्रान्तिर्नास्ति इति वक्तुं शक्यते पूर्वपक्षरीत्या। किन्तु शाखान्तरे न तस्मात् प्राणा उत्क्रामन्ति इति वर्तते। उक्तरीत्या जीवस्य प्रकृतत्वात् तत्र तच्छब्देन कः ग्राह्यः? जीव एव ग्राह्यः। एवञ्च तस्मात् नाम जीवात् न प्राणा उत्क्रामन्ति, प्राणानाम् उत्क्रान्तिः जीवात् नास्ति इति प्रतिषिद्धं भवति। सम्यक्। एवञ्च एतदानुगुण्येन शाखान्तरेऽपि न तस्य प्राणा उत्क्रामन्ति इत्यत्रापि न तस्य इत्यत्र षष्ठ्याः अपादानत्वमेव अर्थः वक्तव्यः। नाम जीवात् प्राणानाम् उत्क्रान्तिर्नास्ति इत्येव अर्थः वक्तव्यः भवति। तस्मादिति च प्राधान्यात् अभ्युदय निःश्रेयसाधिकृतः देही सम्बध्यते न तु देहः। न च न तस्माद् उच्चिक्रमिषोः जीवात् प्राणाः अपक्रामन्ति सहैव तेन भवन्ति इत्यर्थः। सप्राणस्य च प्रवसतः भवत्युत्क्रान्तिः देहात् इति। एवञ्च अन्ततो गत्वा अत्र किं स्थापितम् इत्युक्तौ देह नाम देही यः जीवः वर्तते तस्मात् जीवात् प्राणानाम् उत्क्रान्तिर्नास्ति, जीवे एव अवतिष्ठन्ते। नाम ब्रह्मज्ञानी यः भवति तस्य ब्रह्मज्ञानिनः आत्मन्येव प्राणाः तिष्ठन्ति, ततः उत्क्रान्तिः तेषां नास्ति। एवञ्च ज्ञानी अपि सोपाधिकः इति कृत्वा तस्य सोपाधिकस्य जीवस्य उत्क्रान्तिः न विरुध्यते इति। अवगतम्। एवञ्च एतावत्पर्यन्तं पूर्वपक्षः सञ्जातः। वस्तुतः अत्र प्रथमसूत्रं सिद्धान्तसूत्रम् इति भाति, तत्र सन्देहादिकं दृष्ट्वा। किन्तु न तस्य प्राणा उत्क्रामन्ति इत्यत्र एकदेशिनां शङ्का इव कृत्वा देहात् प्राणानाम् उत्क्रान्तिर्नास्ति इत्यादिकम् उक्त्वा देहिनः सकाशात् प्राणानाम् उत्क्रान्तिर्नास्ति इति व्यवस्थाप्य तदनन्तरं पूर्वपक्षी वदति अयं ज्ञानी सोपाधिकः एव तिष्ठति प्राणानाम् उत्क्रान्तिप्रतिषेधात्, एवञ्च ज्ञानिनः अपि उत्क्रान्तिः सम्भवत्येव इति। अवगतम्? आमाम्। एवञ्च पूर्वपक्षः अत्र जीवस्य उत्क्रान्तिर्वर्तते, नाम ज्ञानिनः उत्क्रान्तिर्वर्तते इत्यत्र पर्यवस्यति। सप्राणस्य च प्रवसतः भवत्युत्क्रान्तिः देहात्, ज्ञानिनः अपि देहात् उत्क्रान्तिर्भवति इति एवं प्राप्ते प्रत्युच्यते। प्रतिषेधादिति चेन्न शारीराद् इति पूर्वपक्षसूत्रं। तत्र सिद्धान्तः एवम् उच्यते, नाम प्रतिषेधात् नाम प्राणोत्क्रान्तिप्रतिषेधात् इति पूर्वपक्षे सति प्राणोत्क्रान्तिप्रतिषेधः देहात् न प्रतिषिध्यते, अपि तु देहिनः सकाशात् प्राणोत्क्रान्तिः प्रतिषिध्यते इति कृत्वा शारीरादेव सः प्रतिषेधः इति कृत्वा तस्य शारीरस्य ज्ञानिनः उत्क्रान्तिः सम्भवति इति प्रथमसूत्रं। तत्र द्वितीयसूत्रम् एवं वर्तते, स्पष्टो ह्येकेषाम् इति। नैतदस्ति नैतदस्ति यदुक्तं परब्रह्मविदोऽपि देहादस्ति उत्क्रान्तिः
उत्क्रान्तिप्रतिषेधस्य देह्यपादानत्वात् इति। यतः देहापादान एव उत्क्रान्तिप्रतिषेधः एकेषां समाम्नातॄणां स्पष्टः उपलभ्यते। नाम तत्र पूर्वपक्षसूत्रे किमुक्तं? प्रतिषेधादिति चेन्न शारीरात्, शारीरादात्मनः प्राणानाम् उत्क्रान्तिः क्रियते। अतः प्राणानां अत्रैव अवस्थानमस्ति, एवञ्च सोपाधिकस्य ज्ञानिनः उत्क्रान्तिरुपपद्यते इति। तन्न शरीरादेव प्राणानाम् उत्क्रान्तिः उत्क्रान्तिप्रतिषेधः इति एकेषां शाखिनां स्पष्टम् अवगम्यते। तदस्ति, पश्यतु। तथा हि आर्तभागप्रश्ने यत्रायं पुरुषो म्रियते उदस्मात् प्राणाः उत्क्रामन्ति उदस्मात् प्राणाः क्रामन्ति अहो नेति इत्यत्र नेति होवाच याज्ञवल्क्यः इत्यनुत्क्रान्तिपक्षं परिगृह्य न तर्ह्ययम् अनुत्क्रान्तेषु प्राणेषु मृतः इत्यस्याम् आशङ्कायाम् अत्रैव समवनीयन्ते इति प्रविलियं प्राणानां प्रतिज्ञाय तत्सिद्धये स उच्छ्वयत्याध्मायत्याध्मातो मृतश्येते इति परामृष्टस्य प्रकृतस्य उत्क्रान्त्यवधेः उच्छ्वयनादीनि समामनन्ति। भवतु। अत्र ह्यः एव अयं विषयः अस्माभिः चिन्तितः। अयं जीवः क्वायं तदा पुरुषो भवति, मरणकाले कुत्र भवति, किमाश्रितो भवति इति जिज्ञासायां तौहयदूचतुः कर्महैव तदूचतुः तौहयत् प्रशंसतुः कर्महैव तत् प्रशंसतुः इत्युक्तं खलु। नाम मृतः जीवः कर्म आश्रित्य तिष्ठति इति। तत्रैव प्राक्तनप्रश्नः वर्तते। नाम कर्मविषयकप्रश्नात् प्राक् अयं विचारः वर्तते। याज्ञवल्क्यं पृच्छति, यत्रायं पुरुषो म्रियते, अयं पुरुषः नाम ब्रह्मज्ञानी पुरुषः यत्र यस्मिन् काले म्रियते उदस्मात् प्राणाः क्रामन्ति, नाम अस्मात् प्राणाः उत्क्रामन्ति वा न वा इति प्रश्नं कृत्वा उदस्मात् प्राणात् क्रामन्ति आहो नेति इति पृच्छति। याज्ञवल्क्यं पृच्छति कश्चन ऋषिः। तदा अयं वदति नेति होवाच याज्ञवल्क्यः प्राणानाम् उत्क्रान्तिर्नास्ति इति वदति। उक्त्वा च तदनन्तरं किं भवति, इदानीं प्राणानाम् उत्क्रान्तिर्भवति चेत् अयं मृतः इति लोके व्यवहारः। यदि प्राणानाम् उत्क्रान्तिर्नास्ति तर्हि न मृतः, अयं जीवति इत्येव स्यात्। तर्हि ब्रह्मज्ञानिनः मरणानन्तरमपि अयं मृतः इति व्यवहारो न स्यात्। किन्तु तथा नास्ति, मृतशरीरं दृश्यते खलु इति शङ्कायां तत्र वदति। यद्यपि प्राणानाम् उत्क्रान्तिर्नास्ति तथापि ते प्राणाः अत्रैव समवनीयन्ते, नाम तेषाम् अत्रैव आत्मनि लयः भवति, स्वरूपलयः भवति। पूर्वम् अस्माभिः चिन्तितं खलु आपीतेः संसारव्यपदेशात् मोक्षपर्यन्तं स्वरूपप्रलयो नास्ति इति। इदानीं ब्रह्मज्ञानिनां मुक्तिकालः, नाम ब्रह्मज्ञानिनां देहपातोत्तरं मुक्तिरेव खलु, तस्मिन् मुक्तिकाले सर्वेषां स्वरूपप्रलयः। एवञ्च अत्रैव समवनीयन्ते इति प्राणानाम् अत्रैव लयं प्रतिपाद्य तदनन्तरं स उच्छ्वयति आध्मायति आध्मातो मृतश्येते इति। लौकिकशरीरे यादृशविक्रियाः दृश्यन्ते ताः सर्वाः अपि विक्रियाः ब्रह्मज्ञानशरीरेपि दृश्यन्ते एव। नाम अन्यः कश्चन अज्ञानी मृतश्चेत् तत् शरीरं यादृशपरिणामादिकं प्राप्नोति, ब्रह्मज्ञानिशरीरेपि तादृशविकाराः आगच्छन्त्येव, विशेषः न भवति। आत्मा इति नाम तत्र जलपूर्णं भवति, जलपूर्णानन्तरम् आध्मातो भवति, आध्मानानन्तरम् अयं मृतः इति सर्वे वदन्ति, इति सर्वं समानं भवति। किन्तु अज्ञानिनः उत्क्रान्तिर्भवति, ज्ञानिनस्तु प्राणाः अत्रैव समवनीयन्ते। प्राणानां लयः यतः भवति अतः अस्य उत्क्रान्तिर्न भवितुम् अर्हति इति। भवतु, एतावत्पर्यन्तं बृहदारण्यके उक्तं। तदनन्तरं
लिङ्क् कुर्वन्ति सद्यः प्रकृते कथं सम्बन्धः वर्तते इति देहस्य देहस्य च एतानि स्युः न देहिनः तत् सामान्यात्। इदानीं पश्यतु, यदि पूर्वं यत्रायं पुरुषो म्रियते उदस्मात् प्राणाः क्रामन्ति, अस्मात् प्राणात् उत्क्रामन्ति वा न वा इति प्रश्नः। अस्मात् इति देहम् आलक्ष्य यदि वदति, नाम देहात् प्राणानाम् उत्क्रान्तिरस्ति वा न वा इति प्रश्ने सति उत्क्रान्तिर्नास्ति इति समाधाने, देहात् प्राणानाम् उत्क्रान्तिर्नास्ति चेत् तर्हि अयं मृतो न स्यादिति शङ्कायां तदनन्तरं अत्रैव समवनीयन्ते स उच्छ्वयसि आध्मातो मृतश्चेते इत्यादिकं देहविषयक मरणचिह्नादिकं वक्तव्यं भवति। यदि उदस्मात् प्राणाः क्रामन्ति इत्यत्र अस्मात् इत्यत्र अस्मत् शब्देन अस्मात् इत्यत्र अस्मादित्यनेन यदि देही गृह्यते, आत्मा गृह्यते, तर्हि आत्मसकाशात् प्राणानाम् उत्क्रान्तिर्नास्ति इत्येतावन्मात्रेण अयं मृतो न भवति इति शङ्का नागच्छति। भवतु इदानीं कश्चन अज्ञानी वर्तते, अज्ञानी मृतः, अज्ञानिनः मरणानन्तरं अयं सोपाधिकः नाम प्राणोपाधिकः सन् अयम् अज्ञानी देहात् बहिरुत्क्रमते। इदानीं प्राणानां देहात् उत्क्रान्तिर्वर्तते, किन्तु देहिनः उत्क्रान्तिर्नास्ति, देहिनः सकाशात्। एवञ्च देहिनः सकाशात् उत्क्रान्तिर्नास्ति इति कृत्वा अयं मृतो न स्यादिति वदन्ति वा? न कोऽपि तथा वदति। एवञ्च देहात् प्राणानाम् उत्क्रान्तिर्नास्ति चेदेव अयं न मृतः इति व्यवहारः। देहिनः सकाशात् उत्क्रान्तिर्नास्ति चेदपि मृतः इति व्यवहारः आगच्छति। अतः अत्र उदस्मात् प्राणाः क्रामन्ति इत्यत्र देहापादानकः एव प्रश्नः। अतः नोत्क्रामन्ति इति कथनानन्तरम् अयं मृतः न वा इति शङ्का आगता, तत् समाधानमपि विवरणमपि दत्तम् इत्यादिकम् उपपद्यते। कन्फ्यूस् जातं वा, अवगतं वा अयं विषयः? किञ्चित् कन्फ्यूस् जातं। किञ्चित् कन्फ्यूस् अस्ति खलु? वदामि। तत्र पूर्वपक्षिणां कः आशयः? प्राणानां देहात् उत्क्रान्तिः न प्रतिषिध्यते, अपि तु देहिनः एव उत्क्रान्तिः प्रतिषिध्यते इति पूर्वपक्षः। अयं पूर्वपक्षः अवगतः। सिद्धान्तः कः वर्तते? देहादेव उत्क्रान्तिः प्रतिषिध्यते, देहिनः उत्क्रान्तिप्रतिषेधो नास्ति इति सिद्धान्तः। अनयोः भेदः अवगतः खलु? देहात् उत्क्रान्तिप्रतिषेधः इति सिद्धान्तः, देहिनः उत्क्रान्तिप्रतिषेधः इति पूर्वपक्षः। तत्र पूर्वपक्षी एकं श्रुतिवाक्यम् उदाहरणत्वेन दर्शितवान्। किमिति? न तस्मात् प्राणा उत्क्रामन्ति इति। तस्मादित्यनेन तच्छब्देन जीवः परामृश्यते। जीवस्य परामर्शे यतः प्रधानत्वात् जीव एव तच्छब्देन उच्यते। एवञ्च न तस्मात् प्राणा उत्क्रामन्ति इत्यनेन जीवात् प्राणाः नोत्क्रामन्ति इति देहिनः प्राणोत्क्रान्तिप्रतिषेधः एव तत्र अवगम्यते इति पूर्वपक्षिणां युक्तिः। इयमपि युक्तिः अवगता? अवगता वा इयं युक्तिः? इदानीं तत्र सिद्धान्तिना श्रुत्यन्तरं तत्र प्रदर्शनीयं, देहादेव उत्क्रान्तिप्रतिषेधः इति। तत्र कीदृशम् उदाहरणं दत्तं श्रुतिवाक्यम् इत्युक्तौ, यत्रायं बृहदारण्यके यत्रायं पुरुषः म्रियते उदस्मात् प्राणात् क्रामन्ति इति वर्तते। तत्र अस्मात् उत्क्रामन्ति इति प्रश्नः। उदिति तत्र छन्दसि व्यवधानं कदाचित् भवति धातोः उपसर्गस्य च। उदस्मात् प्राणाः क्रामन्ति इत्यस्य अस्मात् प्राणाः उत्क्रामन्ति वा न वा इति संशयः भवतु। बृहदारण्यके संशयः कः वर्तते? यदा ब्रह्मज्ञानी मृतो भवति तदा अस्मात् प्राणोत्क्रान्तिर्वर्तते वा न वा इति संशयः।
अत्र अस्मादिति शब्देन देहः ग्राह्यो वा देही ग्राह्यो वा इत्युक्तौ देहः एव ग्राह्यः इति सिद्धान्तः। अस्मात् प्राणाः क्रामन्ति वा न वा इति संशये। कुतः इत्युक्तौ तत्र देहमादाय प्रथमतः विचारं कुर्मः। याज्ञवल्क्यं कश्चन पृच्छति ऋषिः, अस्मात् ब्रह्मज्ञानि देहात् प्राणोत्क्रान्तिरस्ति वा न वा इति। तदा याज्ञवल्क्यः वदति देहात् प्राणोत्क्रान्तिर्नास्ति इति। तर्हि पुनः शङ्का आगच्छति, देहात् प्राणोत्क्रान्तिर्नास्ति चेत् अयं जीवति, देहात् प्राणानाम् उत्क्रान्तौ सत्यामेव खलु मृतः इति। तर्हि ब्रह्मज्ञानिनः यत् शरीरं मृतशरीरं तस्मात् मृतशरीरात् प्राणोत्क्रान्तिर्नास्ति चेत् अयं मृतो न स्यात् इति शङ्कायां तथा नास्ति। प्राणानाम् अत्रैव लयः, एवञ्च शरीरमिदं मृतः इत्येव प्रसिद्धम् इति तत्र समाधानं वदति। समाधानं सर्वम् अवगतं वा अत्र? आम्। एवञ्च अस्मादित्यत्र अस्मादिति शब्देन देहात् ब्रह्मज्ञानि देहात् इति ग्रहणे एव एतादृश संशयस्य समाधानम् इत्यादिकम् उपपद्यते। यदि अस्मत् शब्देन केवलम् आत्ममात्रं गृह्यते, नाम ब्रह्मज्ञानी ब्रह्मज्ञानिनः देहः नास्ति, किन्तु ब्रह्मज्ञानी एव अस्मात् शब्दात् गृह्यते, तर्हि अस्मात् प्राणोत्क्रान्तिरस्ति वा न वा इति प्रश्नः। नाम जीवात् प्राणोत्क्रान्तिरस्ति वा न वा इति। तदा समाधानं वदति प्राणोत्क्रान्तिर्नास्ति। तर्हि तत्र वक्तव्यं किमपि नास्ति। यथा अज्ञानिनां स्वरूपात् प्राणोत्क्रान्तिर्नास्ति। यदा अज्ञानी मृतो भवति तदा अज्ञानी स्वरूपात् प्राणोत्क्रान्तिर्न भवति। एवमेव ज्ञानी यदा मृतः, नाम ज्ञानशरीरं यदा मृतं तदा ज्ञानिन स्वरूपादपि प्राणोत्क्रान्तिर्नास्ति। अतः तत्र विशेषः कोऽपि नागतः। किञ्च अयं मृतो भवति वा न वा इति संशयोऽपि नागच्छति। अवगतं? नाम देहात् प्राणोत्क्रान्तिप्रतिषेधे एव अयं मृतो वा न वा इति संशयः। शारीरात् देहिनः प्राणोत्क्रान्तिप्रतिषेधे अयं मृतो वा न वा इति संशयः नागच्छति। अवगतम्? एवञ्च अयं प्राणोत्क्रान्तिप्रतिषेधानन्तरं अयं मृतो वा न वा इति संशयः आगतः, तस्य समाधानमपि उक्तम् इत्यनेन इदं ज्ञायते। अत्र देहादेव प्राणोत्क्रान्तिप्रतिषेधः कृतः, देहिनः प्राणोत्क्रान्तिप्रतिषेधः न कृतः बृहदारण्यके इति। अन्यथा प्रश्नं प्रतिवचनादिकम् अनन्तरं न सङ्गच्छते इति। देहस्य च एतानि स्युः न देहिनः तत् सामान्यात् न तस्मात् प्राणा उत्क्रामन्ति इत्यत्रैव उत्क्रामन्ति अत्रैव समवनीयन्ते इत्यत्रापि अभेदोपचारेण देहापादानस्यैव उत्क्रमणस्य प्रतिषेधः। एवञ्च स उच्छ्वयित्याध्मायित्याध्मातो मृतश्येते इत्यादिकं सर्वमपि देहधर्मः। देहधर्मत्वात् न तस्मात् प्राणा उत्क्रामन्ति इत्यत्र तस्मादिति तच्छब्देन देहः एव गृह्यते, न तु देही इति। सम्यक्। यद्यपि प्राधान्यं देहिनः इति व्याख्यातं, येषां पंचमी पाठः तेषां तु षष्ठी पाठः तेषां विद्वत्सम्बन्धी उत्क्रान्तिः प्रतिषिध्यते इति प्राप्तोत्क्रान्तिप्रतिषेधार्थत्वात् अस्य च वाक्यस्य देहापादानैव सा प्रतिषिद्धा भवति। देहादुत्क्रान्तिः प्राप्ता न देहिनः भवतु। तोपि अन्यः कश्चन विषयः, अत्र बहवः विषयाः नाम बहवः युक्तयः मिलिताः वर्तन्ते। किमस्ति? बृहदारण्यके देहविषयकप्रश्नादिकं वर्तते इति कृत्वा देहादेव उत्क्रान्तिप्रतिषेधः इति वक्तव्यम् इत्युक्तम्। एवञ्च न तस्य प्राणा उत्क्रामन्ति इत्यत्र तच्छब्देन जीवः गृह्यते।
जीवसम्बन्धि प्राणाः ये सन्ति तेषां देहादुत्क्रान्तिरस्ति वा न वा इत्याशङ्क्य न तस्य प्राणाः उत्क्रामन्ति, तस्य जीवसम्बन्धि प्राणाः नोत्क्रामन्ति, तस्य ब्रह्मज्ञानिनः प्राणाः नोत्क्रामन्ति, शरीरान् नोत्क्रामन्ति इति एकत्र निर्णीतम्। तत्र निर्णीतत्वात् शाखान्तरे न तस्मात् प्राणाः उत्क्रामन्ति इत्यत्रापि तस्मादिति शब्देन देहादित्येव अर्थः वक्तव्यः इति। अन्यथा एकस्य वाक्यस्य एकः अर्थः अपरस्य वाक्यस्य अपरः अर्थः इत्यादिकं स्यात्। किञ्च प्रसक्तस्यैव प्रतिषेधः कर्तव्यः। उत्क्रान्तिः कुत्र प्रसिद्धा? देहादेव उत्क्रान्तिः प्रसिद्धा। नाम अज्ञानिपुरुषस्थले प्राणाः देहात् उत्क्रामन्ति इति प्रसिद्धम्। अतः देहात् देहादेव प्राणोत्क्रान्तिः अन्यत्र अज्ञानि स्थले प्रसिद्धमिति कृत्वा ज्ञानिस्थले देहादुत्क्रान्तिरेव प्रतिषेधव्या। देहिनः उत्क्रान्तिः कुत्रापि न प्रसक्ता, प्रसक्तस्यैव प्रतिषेधः कर्तव्यः, अप्रसक्तस्य प्रतिषेधस्तु न कर्तव्यः खलु। एवञ्च देहादेव उत्क्रान्ति प्रतिषेधः न देहिनः इति। समयः अत्र समाप्तः। किञ्चिदिव भवति तावत् भवतु, महोदय। अत्र स्थापयामः। श्वः पुनः एकवारं स्मारयित्वा इतोपि सूत्रान्तरमपि अस्ति खलु, श्वः पश्यामः। श्वः अस्ति वा पाठः वा परश्वः वा? परश्वः। श्वः नास्ति, परश्वः भवतु। अस्तु आचार्य। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।